पूजयामि वटवे नमः दारिमीपत्रं पूजयामि सर्वेश्वराय नमः देवदारुपत्रं पूजयामि बालचन्द्राय नमः मर्वकपत्रं पूजयामि हेरम्बाय नमः सिन्धुवारपत्रं पूजयामि शूर्पकर्णाय नमः जाजीपत्रं पूजयामि सुराग्रजाय नमः गंडकीपत्रं पूजयामि विभवक्त्राय नमः शमीपत्रं पूजयामि विनायकाय नमः अश्वत्थपत्रं पूजयामि सुरसेविताय नमः अर्जुनपत्रं पूजयामि कपिलाय नमः अर्घ्यपत्रं पूजयामि श्रीगणेश्वराय नमः एकविंशति पत्री पूजनिधि समर्पयामि अद अष्टोत्तर शतनाम पूजनिंच करिष्ये ओम गजाननाय नमः पूर्गानि अक्षिंतरगानि वेस्तु ओम गजाननाय नमः गणाध्यक्षाय नमः विघ्नराजाय नमः विनायकाय नमः वैमातुराय नमः विमुखाय नमः प्रमुखाय नमः सुमुखाय नमः वृत्तिने नमः सुप्रदीपाय नमः सुखनिधये नमः सुराध्यक्षाय नमः सुरारिज्ञाय नमः महागणपतये नमः मान्याय नमः महाकालाय नमः महाबलाय नमः हेरम्बाय नमः दम्पतिवाय नमः अश्वग्रीवाय नमः प्रथमाय नमः राज्ञाय नमः नमोदाय नमः मोदकप्रियाय नमः विघ्नकर्ते नमः विघ्नहन्ते नमः विश्वनेत्रे नमः विराट्पदे नमः श्रीपदे नमः वाग्पदे नमः शृंगारिणे नमः आश्रितवत्सलाय नमः शिवप्रियाय नमः शीघ्रकारिणे नमः शाश्वताय नमः बलान्विताय नमः बलोदीताय नमः भवात्मजाय नमः भावगम्भिने नमः अग्रगामिने नमः मंत्रकृताय नमः चावीकृतवाय नमः सर्वाय नमः सर्वोपन्यासाय नमः सर्वकर्ते नमः सर्वनेत्रे नमः सर्वसिद्धये नमः पांचहस्ताय नमः पार्वतीनंदनाय नमः प्रभवे नमः कुमारगुरवे नमः कुंजरासुरवंदनाय नमः कांतिमते नमः धृतिमते नमः कामिने नमः कवित्वप्रियाय नमः ब्रह्मचारिणे नमः ब्रह्मरूपिणे नमः महोदराय नमः मदोत्कटाय नमः महावीराय नमः मंत्रिणे नमः मंगलस्वरूपाय नमः प्रमदाय नमः जायसे नमः यक्षकिन्नरसेविताय नमः गंगासुताय नमः गणाधीशाय नमः गंभीरेन्द्राय नमः वटवे नमः ज्योतिषे नमः आग्रहचित्पवर्ते नमः अभीष्टवरदाय नमः मंगलप्रदाय नमः अव्यक्तरूपाय नमः पुराणपुरुषाय नमः पुष्टिये नमः पुष्करोनिकृताय नमः अग्रगण्याय नमः अग्रपूज्याय नमः अग्रगामिने नमः अपात्रबलात्मनाय नमः सत्यधर्मिणे नमः सख्ये नमः साराय नमः सरसाम्बीजाय नमः महेशाय नमः विशलांगाय नमः मणिकिंकिमेकलाय नमः समस्त देवतामूर्ते नमः सहिष्णवे नमः सहतोदीताय नमः ब्रह्मविद्याविधानवे नमः जिष्टवे नमः विष्णुप्रियाय नमः भक्तजीविताय नमः जितमनमदाय नमः ऐश्वर्यकारकाय नमः जायसे नमः यक्षकिन्नरसेविताय नमः सहतोदीताय नमः विश्वदृशे नमः विश्वरक्षविधानविदे नमः कल्याणगुरवे नमः उन्मत्तदेशाय नमः अपराजिताय नमः समस्त जगदाधाराय नमः आह्लादचित्तभक्ते नमः मूषिकवाहनाय नमः श्री विघ्नेश्वराय नमः श्री वरसिद्धिविनायक स्वामिने नमः अद दुर्वैग्मं पूजयामि ओम गणाधिपाय नमः दुर्वैग्मं पूजयामि उमापुत्राय नमः दुर्वैग्मं पूजयामि अकुवाहनाय नमः दुर्वैग्मं पूजयामि विभवक्त्राय नमः दुर्वैग्मं पूजयामि मूषिकवाहनाय नमः दुर्वैग्मं पूजयामि कुमारगुरवे नमः दुर्वैग्मं पूजयामि मूषिकवाहनाय नमः दुर्वैग्मं पूजयामि ओम गणेशाय नमः दुर्वैग्मं पूजयामि ओम विघ्नराजाय नमः दुर्वैग्मं पूजयामि एकदन्ताय नमः दुर्वैग्मं पूजयामि श्री वरसिद्धिविनायक स्वामिने नमः नानाविध परिमल पत्रपुष्पाञ्जलिं समर्पयामि तरंग परिमल प्रत्यक्ष धूपं संदर्शयामि श्री वरसिद्धिविनायक स्वामिने नमः साक्षात् प्रत्यक्ष धूपं संदर्शयामि धूपं वनस्पतिरूपे नानागुणेशपुरम् आग्नेयस्वरवदेवानां धूपोऽयं प्रतिगृह्यता दशान्नं गुरोवेदं सुगन्धं सुमनोहर उमासुगुणमस्तुभ्यं गृहाणि ममतापः श्रीवरसिद्धिविनायकस्वामिने नमः साक्षात् प्रत्यक्ष धूपं संदर्शयामि स्थापित प्रत्यक्ष दीपं संदर्शयामि भक्त्या दीपं प्रयच्छामि देवाय परमात्मने राहिमां नविजात् घोर दिव्यज्योतिर्नमोऽस्तुते
दीपराजाय विद्महे स्वप्रकाशाय धीमहि तन्नो ज्योतिः प्रचोदयात् दीपं प्रेच्छामि देवाय परमात्मने राहिमां नरकाब्दोला दिव्यज्योतिर्नमोऽस्तु धूपदीपमन्त्रं शुद्धाचमनीयं समर्पयामि तदङ्गा नारिकेलोपहार सहित मधुरोपहार महानैवेद्यं सम्प्रोक्ष्य राय ఉండే కదా పక్కకు श्री वरसिद्धि विनायक स्वामी नमः नारिकेलोपहार सहित नैवेद्यं सम्प्रोक्ष्य या प्रमेया गुलाबपुष्पायास्तु पुष्पिने बृहस्पति प्रसोदास्थानां मञ्चन्वरुन्वसः फलं मनोरमं पुत्रपौत्रप्रवर्धनं यस्मात् तस्मात् शिवं मे च ततशान्तिं प्रयश्च मे श्री वरसिद्धिविनायक स्वामी नमः मधुरोपहार नैवेद्यं सम्प्रोक्ष्य मधुरोपहार महानैवेद्यं सम्प्रोक्षयेत् చిన్న ప్లేట్ స్కూల్లో చేశారు ప్లేట్ స్కూల్ అంటే పెద్ద అల్లకి కావాలి అదే आणि आपलं आलं थोडं कुछ भी हाय बेबी तो पटेल दा खबर क्या बोलते हैं काल वाल को बृहस्पति అమ్మ కొట్టడం వెంకటఆయన కొట్టు వాళ్ళకి మేడం వాళ్ళు ఎప్పుడు అడ్వకేట్ దగ్గర ఉన్నారు సార్ ఏసీబీ గారు మేడం ఏ అంటే నడవాలి పూజ ఏం చేద్దాం దేవుడు దేవుడు కొబ్బరికాయ కొట్టు ఏ పడేలు రా అలా లక్షణంగా చెప్తున్నాను बृहस्पति प्रचोद श्री वरसिद्धि विनायक स्वामी नमः అది పెట్టేటప్పుడు ఒక్కొక్కటి ఏంటంటమ్మా थोड़ा वेट कीजिए थोड़ा एक आधा घंटा बैठना है तो बैठ सकते नारिकेलोपहार सहित मधुरोपहार महानैवेद्यं सम्प्रोक्षयेत् या प्रसयावलाष्मायास्तु विष्णुने बृहस्पति प्रचोदः यस्मात् तस्मात् शिवं मे च अतशान्तिं प्रयश्च मे మీరు పైకి వచ్చేసేయండి ఈ చేతిలో పట్టుకొని ఆ పదార్థాల మీద ఈ పండ్లు ఈ కొబ్బరి ముక్కల మీద ఒక్కసారి నీళ్లు ప్రోక్షణ చేయండి ఓం ప్రోక్ష పరిశిక్ష శ్లాషణ ప్లావనాన్ని ముద్ర సురభి ముద్రామృషయ గ్రాసముద్రామృషయ ఆ స్వామికి చూపించండి ఓం ప్రాణాయ స్వాహ ఓం అపానాయ స్వాహ ఓం
ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा ओम सत्यस्वारोजानिति मधुरोपहार नैवेद्यं समर्पयामि मधुवाचारुकाय दे मधुक्षेत्र सिद्धः मादिके नसन्तोषते मधुरव्याधि मधुक्षेयः मधुरोपहार महानैवेद्यं समर्पयामि ओम प्राणाय स्वाहा प्राणाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा प्रथमाय नमः द्वितीयाय नमः तृतीयाय नमः चतुर्थाय नमः पंचमे नमः सत्यस्वारोजानिति मधुरोपहार कदली नारिकेलोपहार मधुरोपहार महानैवेद्यं समर्पयामि नैवेद्य सेवनार्थं शुद्ध आचमनीयं समर्पयामि हस्तौ पादौ प्रक्षालनं समर्पयामि श्री वरसिद्धिरङ्गताम्बूलौ ऊपर बैठ जाइए। हिरण्यगर्भवस्तं हेमवे दिवावसो अनन्तविघ्नमदस्यान्तिलयश्चमे किञ्चित् दक्षिणं ताम्बूलानि समर्पयामि ताम्बूलचर्वणार्थम् अक्षतान् समर्पयामि श्रीवरसिद्धिविनायकस्वामिने नमः कोटि परस्तर पूरे नागवल्लिविरहितं भक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां ताम्बूलचर्वणार्थम् अक्षतान् समर्पयामि अनङ्गमण्डलनीलाञ्जनदीपो ॐ हिरण्यमहात्मनोः परव्योत्सान्ति एकदाः ब्रह्मणो भारति एकदैव यजमानम् आदित्येको ददाति सम्राजिं च अवश्यकादिनग्रे लक्ष्मीकान्तिदेव्य मानवदिते द्वाद्वेदो रामचन्द्रं पुरोहि आदित्यलग्नाद्राष्ट्रिया मामलिपादय ॐ अघोरेभ्यो घोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः भगवन् विश्वेश्वराय महादेवाय प्रियंवराय विक्रांतकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः।